ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః. పరవరద సర్వజననీ వశమానయ స్వాహా. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. శివశక్త్యైకరూపిణ్యై ఓం నమః శివాయ. ఓం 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 శ్రీ గురుభ్యో నమః. మొగిలిచల్ల వేణుగోపాల దత్తాత్రేయ స్వామినే నమః. ఓం నవగ్రహాయ నమః. आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः. नवग्रह कवचम. शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवत्सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथियो अष्टौ दशौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अनिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रौ धनार्धी धनवाप्नुयात् दारार्धी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले च अन्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बह्वपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखण्डे नवग्रह कवचं समाप्तम्। ॐ नवग्रहाय नमः। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।